प्रस्तुत है षष्ठ पीठाधीश्वर गोस्वामी श्री वल्लभराय जी महाराज श्री सूरत के कंठ से शुद्ध उच्चारण पूर्वक श्री सर्वोत्तम स्तोत्रम। अथ श्री सर्वोत्तम स्तोत्रम। प्राकृत धर्म नाश्रयम अप्राकृत निखिल धर्म रूपमिति निगम प्रतिपाद्यं यत्तच्छुद्धं साकृतिस्तौमि कलिकालतमश्चन्न दृष्टित्वाद् विदुषामपि संप्रत्यविषयस्तस्य माहात्म्यं समभूद्भुवि दयया निज माहात्म्यं करिष्यन् प्रकटं हरिः वाण्या यदा तदास्वास्यं प्रादुर्भूतं चकारहि तदुक्तमपि दुर्बोधं सुबोधं स्याद्यथा तथा तन्नामाष्टोत्तरशतं प्रवक्ष्याम्यखिलागहृते ऋषिरक्तिकुमारस्तु नाम्नां छन्दो जगत्यसौ श्रीकृष्णास्यं देवता च बीजं कारुणिकः प्रभुः विनियोगो भक्तियोग प्रतिबंध विनाशने कृष्णाधरामृतास्वाद सिद्धिरत्र न संशयः आनन्दः परमानन्दः श्रीकृष्णास्यं कृपानिधिः दैवोद्धार प्रयत्नात्मा स्मृतिमात्रार्तिनाशनः श्रीभागवत गूढार्थ प्रकाशन परायणः साकार ब्रह्मवादैकस्थापको वेदपारगः मायावाद निराकर्ता सर्ववादि निरासकृते भक्तिमार्गाब्जमार्तण्ड स्त्रीशूद्राद्युद्धृतिक्षमः अङ्गीकृत्यैव गोपीश वल्लभीकृतमानवः अङ्गीकृतौ स मर्यादो महाकारुणिको विभुः अदेयदानदक्षश्च महोदारचरित्रवान् प्राकृतानुकृतिव्याज मोहितासुरमानुषः वैश्वानरो वल्लभाख्यः सद्रूपो हितकृत्सताम् जनशिक्षाकृते कृष्णभक्तिकृन्निखिलेष्टदः सर्वलक्षणसम्पन्नः श्रीकृष्णज्ञानदो गुरुः स्वानन्दतुन्दिलः पद्मदलायतविलोचनः कृपादृग्वृष्टिसंहृष्टदासदासी प्रियः पतिः रोषदृक्पातसम्प्लुष्टभक्तद्विड्भक्तसेवितः सुखसेव्यो दुराराध्यो दुर्लभाङ्घ्रिसरोरुहः उग्रप्रतापो वाक्सीधुपूरिताशेषसेवकः श्रीभागवतपीयूषसमुद्रमथनक्षमः तत्सारभूतरासस्त्रीभावपूरितविग्रहः सान्निध्यमात्रदत्तश्रीकृष्णप्रेमाविमुक्तिदः रासलीलैकतात्पर्यः कृपयैतत्कथाप्रदः विरहानुभवैकार्थसर्वत्यागोपदेशकः भक्त्याचारोपदेष्टा च कर्ममार्गप्रवर्तकः यागादौ भक्तिमार्गैकसाधनत्वोपदेशकः पूर्णानन्दः पूर्णकामो वाक्पतिर्विबुधेश्वरः कृष्णनामसहस्रस्य वक्ता भक्तपरायणः भक्त्याचारोपदेशार्थनानावाक्यनिरूपकः स्वार्थोज्झिताखिलप्राणप्रियस्तादृशवेष्टितः स्वदासार्थकृताशेषसाधनः सर्वशक्तिधृक् भुवि भक्तिप्रचारैककृते स्वान्वयकृत्पिता स्ववंशे स्थापिताशेषस्वमाहात्म्यस्मयापहः पतिव्रता पतिः पारलौकिकैः कदानकृते निगूढहृदयो नन्यभक्तेषु ज्ञापिताशयः उपासनादिमार्गातिमुग्धमोहनिवारकः भक्तिमार्गे सर्वमार्गवैलक्षण्यानुभूतिकृते पृथक्शरणमार्गोपदेष्टा श्रीकृष्णहार्दविते प्रतिक्षणनिकुञ्जस्थलीलारससुपूरितः तत्कथाक्षिप्तचित्तस्तद्विस्मृतान्यो व्रजप्रियः प्रियव्रजस्थितिः पुष्टिलीलाकर्तारः प्रियः भक्तेच्छापूरकः सर्वा ज्ञातलीलोतिमोहनः सर्वासक्तो भक्तमात्रासक्तः पतितपावनः स्वयशोगानसंहृष्टहृदयाम्भोजविष्टरः यशः पीयूषलहरीप्लावितान्यरसः परः
लीलामृत रसार्द्रार्द्री कृताखिल शरीर भृते गोवर्धन स्थित्युत्साहस्तल्लीला प्रेम पूरितः यज्ञभोक्ता यज्ञकर्ता चतुर्वर्ग विशारदः सत्य प्रतिज्ञस्त्रिगुणातीतो नज विशारदः स्वकीर्तिवर्धनस्तत्त्वसूत्रभाष्य प्रदर्शकः मायावादाख्यतूलाग्निर्ब्रह्मवाद निरूपकः अप्राकृताखिलाकल्पभूषितः सहजस्मितः त्रिलोकीभूषणं भूमिभाग्यं सहजसुन्दरः अशेषभक्तसम्प्रार्थ्यचरणाब्जरजोधनः इत्यानन्दनिधेः प्रोक्तं नाम्नामष्टोत्तरं शतम् श्रद्धाविशुद्धबुद्धिर्यः पठत्यनुदिनञ्जनः सतदेकमनाः सिद्धिमुक्तां प्राप्नोत्यसंशयः तदप्राप्तौ वृथा मोक्षस्तदाप्तौ तद्गतार्थता अतः सर्वोत्तमं स्तोत्रं जप्यं कृष्णरसार्थिभिः इति श्रीमदग्निकुमार प्रोक्तं श्रीसर्वोत्तमस्तोत्रं सम्पूर्णम्।